హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆంధ్ర పిల్ల. ఈరోజు సంకష్టహర చతుర్థి కాబట్టి గుడిలో పూజ జరిగిందండి. అది మీరు కూడా ఒకసారి చూసేయండి. सर्वसिद्धिप्रदादिकालहवं शरवतनजालहवं दिनादिकालहवं विघ्नराजालहवं तैमातुरालहवं तिमुखालहवं प्रमुखालहवं सुमुखालहवं सुप्रदीपालहवं सुखनिधजेनहवं सुराध्यक्षालहवं सुरारिघ्नालहवं भक्तविघ्नवानालहवं सकामनीपीठदादिकालहवं हेरम्बालहवं लम्बजठरालहवं सस्वद्दिकालहवं महोदारालहवं मदोत्कटालहवं पुराणपुरुषालहवं पुष्टवक्षत्तवारणेनहवं विघ्नोत्तङ्गभुजालहवं शैलेन्द्रकमलोत्सिंहभेदनोत्सुकमानसालहवं स्कलावण्यसुधासारजतेनं वन्दिविग्रहसंस्थितदाधारस्त्रीमुत्तरीरावं शिवालहवं शिवसिदालहवं शैवालहवं महादेवसदालहवं प्रभुवेलहवं पिङ्गलहक्षालहवं विकासुनवेलहवं विवाहनालहवं दिषद्भुजालहवं दिशन्नेत्रालहवं तस्वग्रीवालहवं महोदारालहवं पुण्यकीर्तयेनहवं श्रीमते श्रीसिद्धिबुद्धिशक्तिसहित श्रीमहागणपतये नमः. दूर्वायुग्मपूजा नानाविध परिमलपत्र पुष्पार्चन पूजान् समर्पयामि. धूपं परिहर्पयामि धूपमाघ्रापयामि. ओम नमस्ते सर्वदेवानां धूपोपमाघ्रापयामि. साक्षात् प्रत्यक्षदेवन्दर्शयामि धूपदीपान्तरे शुद्धः आचमनीयं समर्पयामि. नैवेद्यं निवेदयामि प्रोक्ष्यामि धन्यानां दरीगाक्षाय नमः. ओम हिरण्यवाहत्रं मधो पूर्णं दधाते भद्रो धामीति दधात्रं भवति एकदैवतमानः वारुस्तेजो दधारपुरुषमङ्गलज्ञनीराजन्द्रहजामि नीराजनानन्तरं सिद्धागत्पजामि कर्मपुष्पाक्षदासुत्पजामि रक्षान्धारजातुस्करोमि. जय बोलो गणेश महाराज की जय. ओम धाता पुरुषात्यमुदाधारार्कप्रवृत्तान्. ఈ సంకష్టహర చతుర్థి రోజున వినాయకుడికి పూజ చేస్తే మనకున్న కష్టాలు తొలగిపోతాయనేది నమ్మకం. మీకు కూడా ఈ వీడియో నచ్చింది అనుకుంటున్నానండి. థ్యాంక్ యూ.